Yes, Prabhuji. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. We are learning Prahlada Stuti from Srimad Bhagavatam, which is in the 7th canto, 9th chapter. Now we will be learning the 17th verse today. All of you repeat after me. Yasmat Yasmat Priya Priya Apriya Apriya Viyoga Viyoga Samyoga Samyoga Janma Janma Shoka Agnina Shoka Agnina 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 Sakala Yonishu Sakala Yonishu Dahyamanaha Dahyamanaha Dukkha Aushadam Dukkha Aushadam Tat Api Tat Api Dukkham Dukkham Atat Dhiya Atatiya Atat Dhiya Atatiya Aham Aham Bhuman Bhuman Brahmami Brahmami Vada Vada Me Tava Metava Dasya Yogam. Dasya Yogam Translation देखेंगे. The same person who was talking yesterday is again talking today. Miserable condition. O Great One, O Supreme Lord, because of combination with pleasing and displeasing circumstances, and because of separation from them, one is placed in a most regrettable position within heavenly or hellish planets, as if burning in a fire of lamentation. Although there are many remedies by which to get out of miserable life, any such remedies in the material world are more miserable than the miseries themselves. Therefore, I think that the only remedy is to engage in your service. Kindly instruct me, Mataji thoda khatam hone do mera, in such service. Hare Krishna. Since the words are slightly tough, I will be reading twice even the prose mode. Yasmat priya priya viyoga samyoga janma. Yasmat Yasmat Priya Viyoga Sanyoga Janma In order that everyone recites nicely, I am chanting slowly so that you get it. Yasmat priya priya viyoga samyoga janma. Yasmat Priya Priya Viyoga Janma Shokagnina sakala yonishu dahyamanaha
शोकाग्निना सकलयोनिषु दह्यमानः शोकाग्निना सकलयोनिषु दह्यमानः शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तद् अपि दुःखम् अतद्धियाहम् दुःखौषधं तदधियाहम्. Last word we will join this time. Dukkaushadam tad api dukkham atadhiyaham. दुःखौषधं तदपि दुःखम् Bhuman brahmami vadame tava dasya yogam. भूमन् ब्रह्मामि वदतमे योगम्. Bhuman brahmami vadame tava dasya yogam. भूमन् ब्रह्मामि वदमे तव दास्य योगम्. दो लाइन. यस्मात् प्रिया प्रिय वियोग संयोग जन्म शोकाग्निना सकल योनिषु दह्यमानः. यस्मात् प्रिया प्रिय वियोग जन्म शोकाग्निना सकलयोनिषु दह्यमानः. यस्मात् प्रिया प्रिय वियोग संयोग जन्म शोकाग्निना सकल योनिषु दह्यमानः. यस्मात् प्रिया प्रिय वियोग संयोग शोकाग्निना सकलयोनिषु दह्यमानः. दुःखौषधं तदपि दुःखम् अतद्धियाहम्. माता जी दो लाइन चल रहे हैं अभी. दुःखौषधं तदपि दुःखम् अतद्धियाहम्. भूमन् भ्रमामि वद मे तव दास्य योगम्. दुःखौषधं तदपि दुःखम् भूमन् भ्रमामि वद मे तव दास्य योगम्. One more time. दुःखौषधं तदपि दुःखम् अतद्धियाहम्. भूमन् भ्रमामि वद मे तव दास्य योगम्. दुःखौषधं तदपि भूमन् भ्रमामि वद मे तव दास्य योगम्. पूरा श्लोक. यस्मात् प्रिया प्रिय वियोग संयोग जन्म शोकाग्निना सकल योनिषु दह्यमानः. दुःखौषधं तदपि दुःखम् अतद्धियाहम्. भूमन् भ्रमामि वद मे तव दास्य योगम्. यस्मात् प्रिया वियोग संयोग जन्म शोकाग्निना सकलयोनिषु दह्यमानः. दुःखौषधं भ्रमामि तदधियाहम्. भूमन् भ्रमामि वद मे तव दास्य योगम्. One more time. यस्मात् प्रिया प्रिय वियोग संयोग जन्म शोकाग्निना सकल योनिषु दह्यमानः.
दुःखौषधं तदपि दुःखम् अतद्धियाहं भूमन् भ्रमामि वद मे तव दास्ययोगम् यस्मात् प्रिया यस्मात् प्रिय योनिषु दह्यमानः दुःखौषधं तदपि दुःखौषधं भूमन् तदपि भ्रमामि वद दुःखम् मे अतीहमं योगम् वद मे तव दास्य योगम्। चलो सबका हिमालय चढ़ के हो गया. नाउ लेट अस लर्न द इन ट्यून. यस्मात् प्रिया प्रिय वियोग संयोग जन्म यस्मात् प्रिया यस्मात् प्रिया प्रिय प्रिय वियोग संयोग संयोग जन्म जन्म यस्मात् प्रिया प्रिय वियोग संयोग जन्म यस्मात् यस्मात् प्रिया प्रिया प्रिय प्रिय वियोग संयोग संयोग जन्म जन्म शोकाग्निना सकल योनिषु दह्यमानः शोकाग्निना शोकाग्निना सकल सकल योनिषु योनिषु दह्यमानः दह्यमानः शोकाग्निना सकल योनिषु दह्यमानः शोकाग्निना शोकाग्नि सकल सकल योनिषु योनिषु दह्यमानः दह्यमानः दुःखौषधं तदपि दुःखम् अतद्धियाहम् दुःखौषधं तदपि दुःखौषधं दुःखम् तदपि दुःखम् अतत्यहम् दुःखौषधं तदपि दुःखम् अतद्धियाहम् दुःखौषधं दुःखं तदपि सतं दुःखम् तदपि दुःखम् अतत्याहम् अतत्यहम् भूमन् भ्रमामि वद मे तव दास्य योगम् भूमन् भ्रमामि वद मे वद मे तव तव दास्य योगम् दास्ययोगम् भूमन् भ्रमामि वद मे तव दास्य योगम् भूमन् भ्रमामि वद वद मे मे तव तव दास्य योगम् दो लाइन. यस्मात् प्रिया प्रिय वियोग संयोग जन्म शोकाग्निना सकल योनिषु दह्यमानः यस्मात् यस्मात् प्रिया प्रिया प्रिय प्रिय वियोग वियोग संयोग संयोग जन्म जन्म शोकाग्निना सकल शोकाग्निन योनिषु सकल योनिषु दह्यमानः दह्यमानः यस्मात् प्रिया प्रिय वियोग संयोग जन्म शोकाग्निना सकल योनिषु दह्यमानः यस्मात् प्रिया यस्मात् प्रिया प्रिय प्रिय वियोग जन्म संयोग जन्म शोकाग्निना शोकाग्निना सकल सकल योनिषु दह्यमानः दह्यमानः दुःखौषधं तदपि दुःखम् अतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम् दुःखौषधं दुःखौषधं तदपि तदपि दुःखम् दुःखम् अततीयाहम् अदतीयाहम् भूमन् भूमन् भ्रमामि वद मे तव ममि वद मे तव दास्ययोगम् तस्य योगं दास्य योगम् दुःखौषधं तदपि दुःखम् अतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम् दुःखौषधं तदपि सदं दुःखम् तदपि दुःखम् अततीयाहम् भूमन् अदधीयहम् भ्रमामि वद मन् मे तव ब्रह्मामि वद मे तव दास्ययोगम् तास्य योगम् पूरा श्लोक. यस्मात् प्रिया प्रिय वियोग संयोग जन्म शोकाग्निना सकल योनिषु दह्यमानः दुःखौषधं तदपि दुःखम् अतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम्
यस्मात् प्रिया प्रिय वियोग संयोग जन्म लोकानिना सकल योनिषु दुःखौ सतं तत्तपि दुःखं तदिदीयहम् ओमन् ब्रह्मामि वदने दास्य योगम् One more time. Yasmat priya priya viyoga samyoga janma shokagnina sakala yonishu dahyamanaha dukkaushadam tadapi dukkham atadiyaham bhuman brahmami vadame tavadasya yogam. यस्मात् प्रिया वियोग संयोग जन्म लोकानिना सकल योनिषु दह्यमानः दुःखौ सतं तदपि दुःखतद्धियाम् ओमन् ब्रह्मामि वेदमेतवतास्य योगम्. Next verse, text 18. Let us learn individual words in 18th shloka. Saha aham priyasya suhridaha paradevatayaha Leela kathaha tava narasimha virincha gitaha anjaha titarmi anugrunan guna vipramuktah durgani te padayuga alaya hamsa sangaha. Let us see the translation. O my Lord Narsimhadeva, by engaging in your transcendental loving service in the association of devotees who are liberated souls like Hamsas, I shall become completely uncontaminated by the association of the three modes of material nature and be able to chant the glories of your Lordship, who are so dear to me. I shall chant your glories, following exactly in the footsteps of Lord Brahma and his disciplic succession. In this way, I shall undoubtedly be able to cross the ocean of nescience. Nescience का मतलब है ignorance. Let us learn line by line in the prose mode first. Soham priyasya sugrada paradevatayaha. सोऽहं प्रियस्य देवताय Soham priyasya suhrada paradevatayaha. सोऽहं प्रियस्य देवतायाः लीला कथास्तव नरसिंह विरिञ्च गीताः. लीलाकथास्तव निरिञ्चा गीताः.
लीला कथस्तव नरसिंह विरिंच गीताः लीला लीला कथा कथस्तव नृसिंह विरिञ्चा गीताः। अगला लाइन का सेकेंड एंड थर्ड थोड़ा सा टफ है, ध्यान से सुनकर दोहराना। अंजस तितर्म्यनुगृणन् गुण विप्रमुक्ता मुक्ताः अंजस्ति धर्म्य गुण विप्रमुक्तः। मैं एक बार वर्ड बाय वर्ड बोल रहा हूँ, उतना ही रिपीट करना। गृणन, गृणन् अनुगृणन, अनुगृणन् अनुगृणन् यनुगृणन, यनुगृणम् यनुगृणन, यनुगृणन् तितर्म यनुगृणन, तितर्यनुगृणन् अनुगृणन् म भी आधा शब्द है। तितर्म, तितर्म धर्म्य एक थोड़ा स्टेप बाय स्टेप ले रहा हूँ। तितर्म तितर्म यनुगृणन, यनुगृणन् तितर्म्यनुगृणन, तितर्म्यनुगृणन् यनु करके हो जाएगा। तो मैं जैसा बोल रहा हूँ वैसा करो। Don't take your own words, then there can be chance for mistakes. Anjas titarmyanugranan. अंजस्तितर्म्यनुगृणन् अनु शब्द भूल जाओ अभी के लिए टेम्परली। यनु ऐसा यनु करके ओके। अंजस तितर्म्यनुगृणन, तितर्म्य अनुगृणन् ग्रहण नहीं है, गृणन, ग्रहण गृणन् ग्रहण GRUNAN, गृणन। ग्रहण इसके लिए वो शब्द पहला मैंने बोला था। अंजस्तितर्म्यनुगृणन गुण विप्रमुक्ताः, विप्रमुक्तः अंजस्तितर्म्यनुगृणन गुण विप्रमुक्ताः, गुणविप्रमुक्तः दुर्गाणि ते पद युगालय हंस संगः, दुर्गाणि ते पदयुगलाय ससंगः। इतना ब्रेक दिया तो भी पद से संगः एक ही शब्द है, लंबा, ज्यादा ब्रेक नहीं देना है। दुर्गाणि ते पद युगालय हंस संगः, दुर्गाणि ते पदयुगलाय पदयुगलाय अभी दो लाइन। सोहम प्रियस्य सुहृद परदेवतायाः लीला कथस्तव नरसिंह विरिंच गीताः, सोऽहं प्रियस्य सुहृदः परदेवतायाः लीलाकथस्तव नृसिंहविरिञ्चगीताः। सोहम प्रियस्य सुहृद परदेवतायाः लीला कथास्तव नरसिंह विरिंच गीताः, सोऽहं प्रियस्य सुहृद परदेवतायाः लीलाकथास्तव नृसिंहविरिञ्चगीताः। अंजस्तितर्म्यनुगृणन गुण विप्रमुक्तः
दुर्गाणि ते पदयुगालय हंससङ्गः दुर्गाणि ते पदयुगालय दुर्गाणि ते पदयुगलहंससङ्गः साङ्गः अंजस्थितर्म्यनुगृणन् गुण विप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः दुर्गाणि ते पदयुगालय हंससङ्गः हंससङ्गः पूरा श्लोक सोहम प्रियस्य सुहृद परदेवतायाः लीला कथास्तव नरसिंह विरिञ्च गीताः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः सोहं प्रियस्य सुहृदपरदेवताय लीलाकथास्तव निरसिंच गीताः अंजस्थितर्म्यनुगृणन् विप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः. One more time. सोहम प्रियस्य सुहृद परदेवतायाः लीलाकथास्तव नरसिंह विरिञ्च गीताः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः सोहं प्रियस्य सुहृदपरदेवताय लीलाकथास्तव नरसिंह विरिञ्च गीताः अंजस्थितर्म्यनुगृणगुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः. सोहम प्रियस्य सुहृद भरत परदेवतायाः सोहं प्रियस्य सुहृदपरदेवताय सोहम प्रियस्य सुहृद परदेवतायाः सोहं प्रियस्य सुहृदपरदेवताय लीलाकथास्तव नरसिंह विरिञ्च गीताः लीलाकथास्तव नरसिंह विरिञ्च गीताः लीलाकथास्तव नरसिंह विरिञ्च गीताः लीलाकथास्तव नरसिंह विरिञ्च गीताः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः अंजस्थितर्म्यनुगुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः दुर्गाणि ते पदयुगालय हंससङ्गः दुर्गाणि ते पदयुगालय हंससङ्गः दुर्गाणि ते पदयुगालय हंससङ्गः. दो लाइन सोहम प्रियस्य सुहृद परदेवतायाः लीलाकथास्तव नरसिंह विरिञ्च गीताः सोहं प्रियस्य सुहृदपरदेवताय लीलाकथास्तव नरसिंह विरिञ्च गीताः सोहम प्रियस्य सुहृद परदेवतायाः लीलाकथास्तव
नरसिंह विरिञ्च गीता सोऽहं प्रियस्य सुकृतपरदेवताय लीलाकथास्तवनरसिंहविरिञ्चगीताः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः अंजस्थितर्म्यनुगृणगुणविप्रमुक्तः पदयुगालय अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः ते पदयुगालय पुरश्लोक सोऽहं प्रियस्य सुहृद परदेवतायाः लीलाकथास्तव नरसिंह विरिञ्च गीताः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः सोऽहं प्रियस्य सुकृतपरदेवताय लीलाकथास्तवनरसिंहविरिञ्च गीताः अंजस्थितर्म्यनुगृणगुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः सोऽहं प्रियस्य सुहृद परदेवतायाः लीलाकथास्तव नरसिंह विरिञ्च गीताः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः सोऽहं प्रियस्य सुकृतपरदेवताय लीलाकथास्तव नरसिंहविरिञ्चगीताः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः। आज सीखा हुआ श्लोक एक बार मेरे से पारायण होगा, ध्यान से सुनना। वर्स नंबर 17 and 18. First verse number 17. यस्मात् प्रिया प्रिय वियोग संयोग जन्म शोकाग्निना सकल योनिषु दह्यमानः दुःखौषधं तदपि दुःखम् अतद्धियाहम् भूमन् भ्रमामि वद मे तव दास्य योगम्। Verse 18. सोऽहं प्रियस्य सुहृद परदेवतायाः लीलाकथास्तव नरसिंह विरिञ्च गीताः अंजस्थितर्म्यनुगृणन् गुणविप्रमुक्तः दुर्गाणि ते पदयुगालय हंससङ्गः। Repeat after me. Hare Krishna, Hare Krishna, हरे कृष्णा Krishna Krishna, Hare Hare, कृष्ण कृष्ण हरे हरे Hare Rama, Hare Rama, हरे राम हरे राम Rama Rama, Hare Hare. राम राम हरे हरे